विद्या नाम नरस्य रूपमधिकं प्रच्छन्न गुप्तं धनम। विद्या भोगकरी यशः सुखकरी विद्या गुरुणां गुरुः। विद्या बंधुजनो विदेश गमने विद्या परा देवता। विद्या राजसु पूज्यते न तु धनं विद्या विहीनः पशुः। अयि विद्या विनय संपन्नाः विद्यार्जकाः विद्यादातारः वार्तावली दर्शकाः संस्कृत पत्रिकायाः एतस्मिन् नूतने अंके एषः अहं गवीषद्विवेदी सविनयं तत्र भवतां तत्र भवतीनां च स्वागतं करोमि। कार्यक्रम प्रवाचिका रूपेण दायित्वं निर्वहन्ती एषा संस्कृतप्रिया अहं सत्यप्रिया अपि नौमि सर्वान् सुहृदः संस्कृतदर्शकान्। सत्यप्रिये वार्तावली पत्रिका एषा विविध प्रभाग संवलिता अस्ति। सर्वे च अस्माकं प्रभागाः यथेष्टं सर्वान् शिक्षयन्ति अपि। आम गवीश, तत्र आदौ हि क्रमः भवति केन्द्रज प्रभागान्तर्गतस्य सुभाषितस्य। विद्या विनयोपेतो हरति न चेतांसि कस्य मनुजस्य काञ्चन मणि संयोगो नो जनयति कस्य लोचनानन्दम्। विद्या और विनय से संपन्न पुरुष किस मनुष्य का चित्त नहीं हर लेता। सोने और मणि का संयोग भला किसकी आंखों को सुख नहीं देता। वस्तुतः कम से कम दो अद्भुत गुणों के संयोग की प्रशंसा को समझते हुए हमें उन्हें अर्जित करने की ओर सदैव उन्मुख रहना चाहिए। Whose heart doesn't abduct a man endowed with the learning and humility, whose eyes do not the combination of gold and gem give pleasure. In fact, understanding the praise of the combination of at least two wonderful qualities, we should always be oriented towards earning them. विद्यार्जन प्रेरकम् एतत् सुभाषितं तु विश्वे सर्वेभ्यः अपि लाभाय एव कल्पते। सुभाषितात् शिक्षणानन्तरम् अधुना क्रमः अस्ति देशे विश्वे च घटितानां घटनानां संज्ञानस्य। इमाः च वार्ताः अपि ज्ञानं वर्धयन्ति लोके भूतस्य भविष्यमाणस्य च सकल विश्वे विज्ञाप्य प्रस्तूयन्ते अधुना चिताः गतसप्ताहस्य प्रमुखाः वार्ताः प्रवाहमयस्वरेण। संसदः सदनद्वये कोलाहलक्रमे एव केन्द्रप्रशासनेन सततं महत्त्वपूर्णानि विधायिकार्याणि सम्पाद्यन्ते। लोकसभायाम् ऐषमः नेशनल रिसर्च फाउण्डेशन इत्येतत् विधेयकं पारितमभवत्। तत्रैव भारतीयप्रबन्धसंस्थानसम्बद्धविधेयकस्य अनुमोदनाय अपि अनुमतिः प्राप्ता। ऐषमः अनुसन्धानराष्ट्रियशोधप्रतिष्ठानविधेयकमपि तत्र सदने प्रस्तुतमभवत्। प्रधानमंत्री नरेंद्र मोदी पुणे नगरं सम्प्राप्य दगडू सेठ मन्दिरे पूजाम् अनुष्ठितवान्। पुणे नगरे लोकमान्य तिलक राष्ट्रिय पुरस्कारेण अपि प्रधानमन्त्री सम्मानितः जातः। सः पुणे मेट्रो रेलयानस्य प्रथमचरणात्मकं खण्डं हरितध्वज प्रदर्शन पुरस्सरम् उद्घाटितवान्। नागर आवास विकास परियोजनानां शिलान्यासमपि सः कृतवान्। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रगति मैदान इत्यत्र ऐषमः पुस्तकालय महोत्सवस्य उद्घाटनं कृतवती। द्विदिवसीय महोत्सवे एतस्मिन् पुस्तकालयानाम् आधुनिकीकरणम् आङ्किकीकरणं च आधृत्य विमर्शारम्भार्थं विश्वस्य प्रतिष्ठितपुस्तकालयानां विषये परिज्ञाप्यते। एतस्मिन् अवसरे 22 भारतीयभाषासु विशेषाक्षरविन्यासयुतानां पुस्तकानां विमोचनमपि जातम्।
राजधान्यां दिल्ल्यां प्रगतिमैदानस्थले दिल्ली पुस्तकमेलकस्य आयोजनं जुलै मासस्य 29 दिनाङ्कतः अगस्ट मासस्य 2 दिनाङ्कं यावत् जातम्। सूचना प्रसारण मन्त्रालयस्य सचिवः अपूर्वचन्द्रः गतदिने प्रकाशनविभागस्य तत्रस्थं केन्द्रं निरीक्षितवान्। तत्र तेन उक्तं स्वतन्त्रतायाः अमृतमहोत्सवस्य अन्तर्गतम् एतानि पुस्तकानि देशस्य रिक्तजातं लोकान् यावत् प्रापयिष्यन्ति इति। मन की बात इत्येतस्मिन् कार्यक्रमे गते रविवासरे प्रधानमन्त्री स्वतन्त्रतायाः अमृतकालप्रसङ्गे विहितानां विविधानाम् आयोजनानाम् उल्लेखं कृतवान्। तत्र क्रमे प्रधानमन्त्री तिरुपतौ आयोजितस्य राष्ट्रियसंस्कृतसम्मेलनस्य अपि उल्लेखं कृतवान्। बर्लिन नगरे अनुवर्तमानायां विश्वलक्ष्यवेधप्रतियोगितायां भारतीयमहिलातृतयेन प्रथमं स्वर्णपदकं विजितम्। ज्योतिसुरेखावेनं, परनीत कौर, अदिति गोपीचन्दस्वामी इत्येतासां मिश्रितदलेन मेक्सिकोदलं पराभूय एतत् स्वर्णपदकं जितम् अस्ति। भारतेन वेस्टइण्डीज दलविरुद्धम् एकस्पर्धापराजयेन सह स्पर्धाद्वयं विजित्य एकदिवसीया क्रिकेट् शृङ्खला स्वायत्तीकृता। एकदिवसीय शृङ्खलायाः अन्तिमस्पर्धायां भारतीयदलेन वेस्टइण्डीज दलं 200 धावनाङ्कैः पराभूतम्। तावत् 20-20 प्रतियोगितायाः प्रथमस्पर्धायां वेस्टइण्डीज दलेन भारतं 4 धावनाङ्कैः पराजितम्। घटना जातं विज्ञाय सम्प्रति अग्रे सरामः। सत्यप्रिये, किमस्ति अस्मिन् पर्याये वृत्तम्? विद्याधारितम् एव गवीश। दर्शकाः जानन्ति एव भवन्तः, अधीतिबोधाचरणप्रचारणेषु आधारिता अस्ति भारतीया शिक्षापद्धतिः। एतां च शिक्षापद्धतिं प्रभावयुतां कर्तुं प्रशासनेन ऐषमः शताब्द्याः 20-शततमे वर्षे समक्षम् आनीता आसीत् नूतन शिक्षानीतिः। अनतिचिरम् एव च शिक्षानीतेः 3 वर्षाणि पूर्णतां गतानि। अत्र भवतां संज्ञानाय प्रस्तुमः नूतनशिक्षानीतिपरं वृत्तविशेषम्। अविद्यया मृत्युं तीर्त्वा विद्यया मृतमश्नुते। विद्यायाः आदानं विद्यायाः प्रदानं हि वस्तुतः शिक्षा स्वरूपमात्रम्। एतदेव समग्रतः विशुद्धं शिक्षा स्वरूपं स्वीकृत्य भारतेन स्वीयं गुरुत्वम् अधिविश्वमस्ति संसाधितम्। अथ कालक्रमेण एषा शिक्षा प्रक्रिया युगानुरूपत्वमपि प्राप्ता एव। अथ मध्यकाले विच्छिन्नतां गता भारतीया शिक्षा व्यवस्था पारतन्त्र्य शृङ्खलां प्रसह्य स्वातन्त्र्यदीपं च अवाप्य अन्ततः पुनरपि समुन्नतिं प्रति संसृता। स्वातन्त्र्योत्तरकाले समाजे नवाकार प्रदानात्मिकां शिक्षामुद्दिश्य प्रथमशिक्षानीतिप्रकल्पनाय राष्ट्रियशिक्षानीतिः सङ्घटितं गता। ततश्च यथापेक्षं संशोधिता सर्वेभ्यः समानशिक्षावसरप्रदानात्मिका च द्वितीया शिक्षानीतिः अपि सम्प्रस्तुतं गता। ततः 21शताब्द्याः नवे आत्मनिर्भर भारते नवोर्जाभरितेभ्यः सृजनात्मकशक्तिसम्पन्नेभ्यः भारतीयेभ्यः नूतनशिक्षानीतेः आवश्यकता समनुभूता। तदा रचितं गता सर्वाङ्गीणविकाससंवाहिका, सर्जनशीलात्मिका, कौशलसंवर्धिका, वृत्त्यवसरप्रदानात्मिका च तृतीया राष्ट्रिया शिक्षानीतिः, या हि साकाररूपं प्राप्ता 20-उत्तर-20-शततमे वर्षे प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रशासने। राष्ट्रीय शिक्षा नीति में ट्रेडिशनल नॉलेज सिस्टम से लेकर फ्यूचरिस्टिक टेक्नोलॉजी तक उसको बराबर एक बैलेंस वे में उसको अहमियत दी गई है। चतुर्षु स्तरेषु संकल्पितायाः शिक्षाव्यवस्थायाः मुख्यमुद्देश्यम् आरम्भतः एव बालेषु नैतिकमूल्यानां विकासः, तर्काधृतस्य आचारस्य सम्प्रवेशः, कार्यक्षमतावर्धनं, सर्वविधकुशलतापादनं, करुणा, सहानुभूति, साहसरचनात्मकता, कल्पनाशक्ति, वैज्ञानिकचिन्तनादीनां च संवर्धनम् अस्ति। एषा नूतना शिक्षानीतिः शिक्षायाः 4 अपि चरणेषु प्रायोगिकशिक्षाधिगमप्रक्रियां सविशेषम् आश्रयति। एकतः तु एषा नूतना शिक्षानीतिः आबाल्यकालात् मातृभाषायां शिक्षाप्रदानम् अनुशंसयति। तत्रैव प्रारम्भतः एव विद्यालयेषु
भारतीयसंस्कृतिसमुन्नायिकां संस्कृतभाषामपि अनिवार्यत्वेन पाठयितुं प्रेरयति। विश्वविद्यालयस्तरे अपि विद्यार्थिनां रुच्यनुगुणं संस्कृतभाषा शिक्षणस्य व्यवस्था प्रकल्पिता अस्ति, येन विचारशीलाः मानवाः भूत्वा युवानः सुष्ठु समाजस्य निर्माणे अधिकाधिकं योगदानं कुर्युः। शिक्षानीतौ वृत्यवसरसर्जनाय कौशलविकासयोजनानुगुणं कौशलविकासादिविश्वविद्यालयानां स्थापना विधीयमाना अस्ति, येन कौशलप्रशिक्षणम् अवाप्य युवानः वृत्यवसरं प्राप्नुवन्तु। आत्मनिर्भर भारतस्य निर्माणे महत्वपूर्णां भूमिकां च आवहन्तु। अथ नवीन आत्मनिर्भर भारत निर्माणेन देशं विश्वपटले समुन्नयन्तु इति। वार्तावली वृत्तं डीडी न्यूज़। विद्याम् अर्जयन्तः वयं सर्वे सकल विश्वाय मंगलं प्रार्थयामहे। सत्यं, वस्तुतः शिक्षा तु सर्वेषां मानवानां कृते अनिवार्या एव। अधुना अग्रिमे त्रिज्याप्रभागे तावत् शिक्षासम्बन्धम् एव संवादम् आदाय वयम् उपस्थिताः स्मः। शिक्षाधारिते एतस्मिन् संवादे भवन्तः अवलोकयन्तु इन्दौरस्थायाः IIT इति संस्थायाः प्राध्यापकं, भारतीय ज्ञानपरम्परा संपोषकं, शिक्षानीतिज्ञं च प्रोफेसर GS मूर्तिवर्यम्। प्रियदर्शकाः नमस्कारः। अद्य वार्तावल्याः साक्षात्कारक्रमे अस्मत्समक्षम् उपस्थितः अस्ति तत्र विज्ञानविषयस्य प्राध्यापकः विशिष्टः, यः IIT इन्दौर इत्यत्र अध्यापयति। अथ संस्कृतेपि तथैव रुचिमान् अस्ति, संस्कृतसम्भाषणे अपि दक्षः अस्ति। अथ IKS अर्थात् भारतीयज्ञानपरम्परायाः अपि राष्ट्रीयसंयोजकरूपेण कार्यं करोति। महोदय, अहम् आदौ नमस्करोमि, स्वागतं च करोमि वार्तावल्यां। नमस्करोमि। प्रश्नावलीम् आरभे अहं वस्तुतः प्रथमः प्रश्नः एषः मम, यत् विज्ञानस्य नाम प्रखरः आचार्यः अपि कथमिव संस्कृतेन नाम सम्भाषणं करोति इति कृपया नाम रुचिः कथं संस्कृतं प्रति एवम् आगता इत्यस्मिन् विषये प्रारम्भे अस्मदीय दर्शकान् विज्ञापयतु। पूर्वं महोदय अहं केन्द्रीयविद्यालयछात्रः अस्मि। अहं पूर्वं केन्द्रीयविद्यालये 5th कक्षातः 9th कक्षापर्यन्तं किञ्चित् संस्कृतम् अधीतवान्। अनन्तरं गृहेषु अपि मम मातापितरौ यत् पूजादिविषयेषु प्रार्थना तत्सर्वं संस्कृते एव जायते खलु, तथा किञ्चित् तत्र रुचिः तथा जाता। अनन्तरं पूर्वम् अहम् अमेरिकादेशायां तत्र ऑरेगन् स्टेट् यूनिवर्सिटी मध्ये अपि प्राध्यापकः अस्मि। तत्र किञ्चित् संस्कृते सम्भाषणं कर्तुं किञ्चित् रुचि अपि तत्रैव जाता, जागरणीया वृद्धा। तत्र संस्कृतभारती यद् बहवः सन्ति खलु, सम्भाषणशिबिराः ते प्रचालयिष्यन्ति। तत्र गत्वा किञ्चित् संस्कृतम् अधीतवान्, अहं सम्भाषणं कर्तुम् अधीतवान्। संयुक्तराज्य अमेरिकादेशे एवं भवान्? आम्, तत्र ऑरेगन् स्टेट् यूनिवर्सिटी मध्ये अहं तत्र प्राध्यापकः प्रायः 14 वर्षेषु अहं तत्रैव आसम् तत्र। तर्हि विज्ञानदृशा नाम संस्कृतस्य नाम सम्बन्धः यः अस्ति, कथं भवता भावितम् एवं यत् एवं सम्बन्धः अस्ति, तर्हि नाम शोधकर्मणि अपि संस्कृतस्य उपादेयता नाम का एवं कथं ज्ञातवान्, कदा? तत्तु बहु चित्रमस्ति महोदय। किमर्थं चेत् अहं संस्कृते तु रुचिः किञ्चित् अस्ति, अनन्तरं किन्तु भारतीयज्ञानपरम्परायाः रुचिः तु संस्कृततः न वैज्ञानिकविषयेषु एव आगता। किमर्थं चेत् अहं मूलतः कृषिविज्ञानशास्त्रे अहं कार्यं गवेषणकार्यं करिष्यामि, इदानीमपि करिष्यामि। तत्र आविश्वे, भारते एव न आविश्वे यदि वयं पश्यामः चेत् उर्वरकं यदि वयं स्थापयिष्यामः भूम्यां सस्यवर्धनार्थं, तत्र यदि वयं पश्यामः चेत् आविश्वे भूमि यदा तत्र स्थापयिष्यामः निस्सारं भवति, भविष्यति, अनुर्वरभूमिः भवति, ततः अनुर्वरकभूमिः भविष्यति। तस्य समाधानं किम् इति विश्वस्य समस्या अधुना। तत्र समाधानं कर्तुम् अहं किञ्चित् बहु मॉडर्न् सैन्स् वदामः खलु, तद् मेथड्स् उपयुज्य अहं किञ्चित् शोधकार्यं कृतवान्। किञ्चित् समाधानमपि तत्र आगताः तत्र। अस्तु।
तथा संस्कृतिरुचिकारणात् अहं वृक्षायुर्वेदः इति एवं पुस्तकमस्ति आचार्यसुरपालेन विरचिता सहस्रवर्षाधिकपूर्वं तत् अहम् एकवारं गृहीत्वा तस्य अध्ययनं कुर्वन् आसम्। अस्तु। यथा कुर्वन् आसं तथा तत्र दृष्टवान् एकं कुणपजल इति किञ्चित् लिक्विड् फर्टिलैजर् वदामः, द्रव उर्वरक, तस्य किञ्चित् तत्र दत्तमस्ति, कथा निर्माणं करणीयं, तस्य उपयोगं किमर्थं कथा करणीयम्, एतत् सर्वं तत्र आचार्यस्वरूपपालेन विरचितं। तत् दृष्ट्वा अहं चिन्तयिष्यामि, यथा अहं 2 संवत्सरं तत्र मॉडर्न् सैन्स् उपयुज्य तत् कृतवान् अहं साइल् फर्टिलिटी सारतां वर्धनार्थं, सारवर्धनार्थं, तदेव आचार्यसुरपालेन सहस्रवर्षाधिकं पूर्वमेव विरचितः। तत् अहं तन् दृष्ट्वा अहं चिन्तितवान्, बहु एतत् अस्माकं ज्ञानपरम्परायाः आध्यात्मिकज्ञानम् एव न, पूर्वं तथैव मम भाति, आध्यात्मिकविषये एव अस्ति, तत्र संस्कृतं वदामः चेत् आध्यात्मिकविषयः एव अस्ति इति। किन्तु तदहं ज्ञातवान्, आध्यात्मिकविषये एव न, लौकिकप्रयोजनार्थम् अपि बहवः विषयाः सन्ति। यदि वयं तद् गृहीत्वा वयम् अद्य मॉडर्न् एजुकेशन् यत् अस्ति तेन सह युज्यामः चेत् यत् अधुना यत् किञ्चित् समस्याः सन्ति सामाजिकविषये अथवा लौकिकविषये, तदेव न, आगामी समस्याम् अपि समाधानं कर्तुं शक्नुमः। ततः संस्कृतस्य ज्ञानं, संस्कृतभाषा अध्ययनं विना एतत् कर्तुं कोऽपि न शक्यते। किमर्थं चेत् ट्रान्स्लेशन् कुर्मः चेत् तथा समीचीनं न भविष्यति महोदय। भाषायाः ज्ञानम् आवश्यकं। यदि एतत् टेक्निकल् टेक्स्ट् सन्ति, टेक्निकल् नालेड्ज्, संस्कृतस्य भाषाज्ञानमपि आवश्यकम्, अतः एव तत् रुचिः जाता। तर्हि सामान्यजनाः ये सन्ति ते रामायणं, महाभारतं, वेदाः वा एवमेव जानन्ति, परन्तु कृषिशास्त्रग्रन्थाः अपि, कृषिशास्त्रस्य ग्रन्थाः अपि सन्ति, यथा भवता उक्तं वृक्षायुर्वेदः एकः, तथैव नाम अन्ये ग्रन्थाः बहवः सन्ति महोदय। अस्माकं यदि वयं पश्यामः चेत् बहु ज्ञानविषये, बहु शास्त्रविषये अस्माकं भारतीयाः बहु प्रखरपण्डिताः सन्ति। इदानीं भारतीयज्ञानपरम्परायां कृषिविषयशास्त्रे वदामः चेत् विश्वस्य प्रथम कृषि टेक्स्ट् बुक् वदामः चेत् कृषिपराशर 1200 2500 इयर्स् पूर्वम् अस्माकं भारतदेशे एव विरचिताः ऋषिपराशर अनन्तरं कृषिपराशर, वृक्षायुर्वेद, मानसोल्लास, उपवनविनोद, कृषिगीता, मुस्का दर्रे फन्नी फलाहत, फारसी भाषायां, मलयाल भाषायां कृषिगीता। कश्चन आधारः स्यात् संस्कृतस्यापि, नाम आधारेण आम्, ज्ञानपरम्परा तत्तु संस्कृते एव सन्ति खलु। सर्वाणि पुस्तकानि सन्ति, बहवः पुस्तकानि सन्ति महोदय। एतत्तु इदानीम् अधुना वयं ज्ञास्यामः, जानामि, किन्तु के तत्र पुस्तकाः सन्ति पूर्वं तु इदानीं वयं न जानीमः। किमर्थं चेत् सर्वे अस्माकं ग्रन्थालये अस्ति। सत्यं, तस्य निष्कासनीयं, पठनीयं, गवेषणीयं, तदेव तत् ज्ञानपरम्पराया अग्रे नेतुं शक्नुमः वयं। तत्र भवान् भारतीयज्ञानपरम्परायाः राष्ट्रीयसंयोजकरूपेण अपि कार्यं नाम कुर्वन् अस्ति। तर्हि मम प्रश्नः सम्बद्धः एव एतेन एव। वस्तुतः भारतीया या धरा अस्ति विद्वद्भिः विद्यया एव विशेषतः नाम सुपरिचयिता अस्ति, नाम सुपरिचिता अस्ति सर्वैः। तर्हि एतस्मिन् क्रमे शिक्षा माहात्म्यं यत् नाम प्राक्तनम् आसीत्, अथ अद्यतनं यत् शिक्षा माहात्म्यम् अस्ति, शिक्षायाः स्वरूपं वा अस्ति, तयोः मध्ये भेदः अपि दृश्यते अस्माभिः। तर्हि नाम यत् आगतं परिवर्तनम् अस्ति, तत् परिवर्तनं नाम तत्र का विशेषता अस्ति, नाम का तत्र सम्यक् नास्ति, तद्विषये किञ्चित् बोधयति भवान्? महोदय, इदानीं यदि आधुनिकशिक्षापद्धतिं वयं पश्यामः चेत् अस्माकं भारतीय शिक्षापद्धतिः विभिन्नमस्ति। किमर्थं चेत् तत्र दृष्टिः भिन्ना, भारतीयदृष्टिः अस्माकं भारतीयशिक्षापद्धतिषु सन्ति। आधुनिकपद्धतिशिक्षापद्धत्यां भारतीयदृष्टिः नास्ति। इदानीं किं भारतीयदृष्टिः इत्युक्ते किं वयं पश्यामः, यदि एन्वैरन्मेण्टल् विषये पश्यामः, पर्यावरणविषये पश्यामः चेत् यत् पर्यावरणं कथं वयं द्रष्टव्यम्
इति तस्य तत्र दृष्टि भिन्नमस्ति। ईशावास्यमिदं सर्वम् इति वयं वदामः अस्माकं भारतीयज्ञानपरम्परासु। तदेव भारतीयदृष्टिः अस्ति। यदि वयं मॉडर्न एजुकेशन मध्ये पश्यामः चेत् एतत् सर्वं मम कृते अस्ति, अहं तस्य स्वामी भवामि, तथा उपभोग्यं सर्वम्, एतदेव तस्य दृष्टिः अस्ति। तत् यदि वयं तत् दृष्टि गृहीत्वा अग्रे गच्छामः चेत् बहवः इदानीं पश्यामः खलु एन्वायरन्मेण्टल् डिसास्टर्स्, क्लैमेट् चेञ्ज्, एतत् सर्वाणि एतत् समस्याः सन्ति। तत् दृष्टि अनुसरम् एतत् भविष्यन्ति। अतः दृष्टिपरिवर्तनं करणीयं। भारतीयदृष्टि आनयिष्यामः चेत् एतत् समग्रविकासं प्राप्तुं शक्नुमः। अतः नाम भवान् तु संयोजकः अपि अस्ति। अभिनवशिक्षानीतिः या आगता अस्ति वर्षत्रय प्राग्वर्त् नाम पूर्वमेव, तर्हि तत्र संयोजकरूपेण भवान् किं वक्तुम् अर्हति? यतोहि वयं वस्तुतः किं शृण्मः, तत्र सम्मेलनं जायमानमस्ति, सङ्गोष्ठी जायमाना अस्ति, चर्चासत्रमस्ति, बहुवारं श्रुतवन्तः सर्वे। तर्हि सा नीतिः नाम कथमिव अनुवर्तमाना अस्ति शिक्षा जगति, तस्मिन् विषये वयं ज्ञातुकामः। अस्तु महोदय, चर्चा तद्विषयः तु वरं, किन्तु अग्रे कार्यं तु करणीयं खलु। वयं तु अस्माकं भारतीयज्ञानपरम्पराविभागे एतत् कार्यमेव कुर्वन् आसम्। अत्र मम गणेन सह किं प्रचलति, वयं यदि शिक्षाक्षेत्रं गृह्णामः, शिक्षाक्षेत्रे प्राथमिकस्तरे वयं पश्यामः चेत् बहवः कार्याणि तत्र NCERT येन सह प्रचलन्ति। तथा एव माध्यमिकशिक्षायाम् उच्चशिक्षायां तथापि बहवः प्रचलन्ति। गवेषणमपि वयम् अत्र करिष्यामः। किमर्थं चेत् एतत् वयं शिक्षापद्धति ज्ञानपरम्परा वदामः चेत् स्थगितं भविष्यति चेत् तद् ज्ञानपरम्परा नास्ति। नूतनविषयाः अन्वेषणीयाः। अनन्तरम् एतत् ज्ञानम् अस्माकम् एतत् समस्याः सन्ति तस्य परिष्कारार्थमपि किञ्चित् ज्ञानम् उपयुज्य परिष्कारं साधनीयाः अपि। तथा अनन्तरम् अग्रे यत् अस्माकं शिष्याः सन्ति तां शिक्षणीयाः। अनन्तरं तथा एव ज्ञानम् अग्रे गन्तुं शक्नोति। तदेव जीवन्तपरम्परा वयं वदितुं शक्नुमः। अतः तत् कार्यम् अत्र भारतीयज्ञानपरम्परागे वयं कुर्वन् आसम्। दर्शकाः, एषः आसीत् साक्षात्कारस्य एतस्य प्रथमभागः। द्वितीयभागे वयं ज्ञास्यामः यत् कथमिव संस्कृतस्य उपादेयता शिक्षानीत्याम् अभिनवायां शिक्षानीत्याम् अस्ति इति। ज्ञानप्रदः संवृत्तः एषः संवादः। एतादृशान् संवादान् अवलोक्य वस्तुतः लाभान्विताः भवेयुः सर्वे। ज्ञानप्रदं नीतिप्रदं संवादं श्रुत्वा साम्प्रतं चलामः बालवत् खेलक्रमे किमपि नवीनं ज्ञातुं पठितुं वा। ज्ञातवती, भवान् अपि बालानाम् इव कार्टून्स् इत्यस्मिन् अर्थात् अनुप्राणितचलचित्रे प्रीतिमान् खलु? कथं न, मनोरञ्जनेन सह भाषावबोधः यदि स्यात् तर्हि कः न भवतात् अनुप्राणितचलचित्रप्रियः। तर्हि अत्र सर्वे सम्मिल्य वेदिका समवायेन निर्मितम् अनुप्राणितचलचित्रविशेषम् अधुना सानन्दं पश्यामः। भात
उत्कृष्टा निर्मितिः। बालाः तु अवश्यमेव एतानि अनुप्राणितानि चलचित्राणि दृष्ट्वा उत्फुल्लाः स्युः। निश्चितम् एव। दर्शकाः, अधुना कार्यक्रमस्य अर्धहोरावधिकः कालः समाप्तप्रायः। तस्मात् विरमामः अत्र। नूतनस्य अङ्कस्य सज्जतायै च अनुज्ञाप्याः वयम् पुनः नूतनविषयान् आदाय उपस्थास्यामः। तावद् अधुना शिवमये श्रावणमासे शिवं शङ्करं स्मरन्तः वयमपि पुनः सर्वान् नमस्कुर्मः। शिवोऽहं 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 शिवोऽहं